स्वाहा। हरिः ॐ भूर्भुवः स्वः। नमस्ते रुद्रमन्यव उतो the इह ते नमः। बाह्व्यामुत ते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः। जामिहुं गिरिशन्तहस्ते विवृगस्तवे शिवाङ्गीद्रतां कुरु माहि गुंसेः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि तथा नः सर्वमिजगदयक्ष्मगुसुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिघक अहिंश्च सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराचिः परासुव। असौजस्ताम्रो अरुण उत गृहो सुमङ्गलः ते चैनग्नो रुद्रा अभितो दिक्षु सरिताः सहस्रशो वैखाग्गुहेण ईमहे। असौजो वसपतिनीरग्रीवोऽभिलोहितः उतैनं गोपा अदृसरन्नदृसरन्नुदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो देहस्य स्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वन्स्वमुभयोराज्ञोर्जाम् याश्च ते हस्त इहवः परादा भगवो वप। विजयन्धनुः कपर्दिनो विशल्यो बाणवामुत अनेशन्नस्य जा इहव आपुरुषनिखङ्गतिः जातेः।